नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। अस्मिन् शतकस्य बृहत्तमवाणिज्यसमयः सत्वरमेव प्रवृत्तिबद्धम् आयातीति भारत US स्थानपतिः श्री सर्जियो गोर महोदयः अभिप्रैति स्म। मुम्बै नगरे समागत सिटी इंडिया अधिवेशने सः इत्थं प्रस्तौति स्म। गुरुवारे भारतराष्ट्रम् आगताः अमेरिका राष्ट्रस्य प्रतिनिधयः एतदर्थं केन्द्रमन्त्रिणं श्री पीयूष गोयल महोदयं मिलिष्यन्ति। अतः परं श्री ट्रम्प महोदयः भारतराष्ट्र प्रधानमन्त्रिणा श्री नरेन्द्रमोदी महोदयेन साकं भाषणं करिष्यति च। अमेरिका राष्ट्रे भारतराष्ट्र निक्षेपाः अतिबृहद्रूपेण एव वर्तन्ते। 20.5 बिलियन् कोटि डॉलर रूप्यकाणि अमेरिका राष्ट्रे निक्षेपरूपेण भारतराष्ट्रेण प्रख्यापितः अस्ति। वैद्यकीय निर्णायकधातूनाम् अर्धचालकानां मेखलासु एव भारतराष्ट्रेण मिलित्वा एव वर्तितुं US राष्ट्रस्य पद्धतिः। केरळराज्यस्य रथ्यपरिवहनप्राधिकरणम् अथवा RTA वाहनानां परिवर्तनविषये नूतन 18 परिवर्तनानि प्रवृत्तिपथम् आनेतुं निश्चिताय। वाहनानां वर्णव्यतियाने वाहने स्थाप्यानि स्टिकर्स् दीपानि च स्वमेधया एव RTA संघस्य अनुमतिं विना कर्तुं शक्यते इत्येव नूतननिर्णयः। एतद्वारा 50% यावत् दृष्टिमाच्छादकं सन् फिल्म्स् वाहने अङ्कनं कर्तुं शक्यते। वाहने उच्चभाषिण्याः तथा एव उपस्थरणानि पादकडाः विपर्ययध्वनिः स्थिरीकरणसंवेदाः प्रभृतीनि स्वेच्छया एव कर्तुं वाहनस्वामी प्रभवति इत्येव नूतननिर्णयस्य विशेषताः। धन्यवादः।